नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सततं महालक्ष्म्यै नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णवै च नमो नमः सर्वसम्वत्स्वरूपिण्यै सर्वाराध्यै नमो नमः हरिभक्तिप्रदात्र्यै च नमो नमः कृष्णपक्षस्थितायै च कृष्णेशायै नमो नमः चन्द्रशोभास्वरूपायै रत्नपद्मे च शोभने देव्यै महादेव्यै नमो नमः नमो वृद्धिस्वरूपायै वृद्धिदायै नमो नमः या लक्ष्मी क्षीरसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राज्यलक्ष्मी नृपालये गृहलक्ष्मीश्च गृहिणा गेहे च गृहदेवता सागरे जात दक्षिणायज्ञकामिनी आदितिर्देवमाता त्वम् कमला कमलालये स्वाहात्वं च हबिर्दानि कन्यादानि स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वधा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं हिंसा वर्जिता च वरदा शारदाशुभा परमार्थप्रदात्वं च हरिदास्य प्रदापरा परा यया विना जगत् सर्वं जीवनवृतं च विश्वं च शश्वत् सर्वं यया विना सर्वेषां च परामाता माता रूपिणी धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनं धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषा सर्वरूपतः मातृहीनस्तनां धस्तु स च जीवधी दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपा त्वं प्रसन्ना भवाम्बिके वैरिग्रस्तञ्च विषयम् देहि मह्यं सनातनी अहं यावत्त्वयाहीन बन्धुहीनश्च भिक्षुक सर्वसम्पत्तिहीनश्च तावदेव हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं प्रभावं च प्रतापञ्च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च कृष्णप्रियायै सततम् महालक्ष्मी नमो नमः पद्मपत्रेक्षणाय च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णवी च नमो नमः सर्वसम्वत्स्वरूपिण्यै सर्वाराध्यै नमो नमः हरिभक्तिप्रदात्रै च हर्षदात्र्यै नमो नमः कृष्णपक्षस्थितायै च कृष्णेशायै नमो नमः चन्द्रशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठातृ देव्यै महादेव्यै नमो नमः नमो वृद्धिस्वरूपायै वृद्धिदायै नमो नमः या यालक्ष्मी क्षीरसागरे स्वर्गलक्ष्मीरिन्द्रगेः राज्यलक्ष्मी नृपालये गृहलक्ष्मीश्च गृहिणी गेहे च गृहदेवता सुरभिस्सागरे जात दक्षिणायज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहात्वं च हविर्दानि कन्यादानि स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वधा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसा वर्जिता च वरदा शारदाशुभा परमार्थप्रदात्वं च हरिदास्य प्रदा परा यया विना जगत् सर्वं भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शश्वत् सर्वं यया विना सर्वेषां च परा माता रूपिणी धर्मार्थकाममोक्षाणाम् च कारणरूपिणी यथा माता स्तनं धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनस्तनां धस्तु स च जीवधी दैवतः त्वया जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपा त्वं प्रसन्ना, प्रसन्ना भवाम्बिके वैरिग्रस्तञ्च विषयं देहि मह्यं सनातनी अहं यावत्त्वयाहीन बन्धुहीनश्च भिक्षुक सर्वसम्पत्विहीनश्च तावदेव हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं प्रभावञ्च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेवच च नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सततम् महालक्ष्म्यै नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्वत्स्वरूपिण्यै सर्वाराध्यै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णपक्षस्थितायै च कृष्णेशायै नमो नमः चन्द्रशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठातृ देव्यै महादेव्यै नमो नमः नमो वृद्धिस्वरूपायै वृद्धिदायै नमो नमः या लक्ष्मी क्षीरसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राज्यलक्ष्मी नृपालये गृहलक्ष्मीश्च गृहिणी गेहे च गृहदेवता सुरभिस्सागरे जात दक्षिणायज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहात्वं च हविर्दानि कन्यादानि स्वधा स्मृता त्वं हि विष्णुस्वरूपा च वसुंधरा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसा वर्जिता च वरदा शारदाशुभा परमार्थप्रदात्वं च हरिदास्य प्रदापरा ययाविना यया विना जगत् सर्वं भस्मीभूतमसारकं च विश्वं च शश्वत् सर्वं यया विना सर्वेषां च परा माता रूपिणी धर्मार्थकाममोक्षाणाम् च कारणरूपिणी यथा माता स्तनं धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनस्तनां धस्तु स च जीवति दैवत त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तञ्च विषयं देहि मह्यं सनातनी अहं यावत्त्वयाहीन बन्धुहीनश्च भिक्षुक सर्वसम्पत्तिहीनश्च तावदेव हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं प्रभावञ्च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे र्यमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च